अथ 24 सर्गः। सा वीरसमिती राज्ञा विरराजव्यवस्थिता शशिना शुभनक्षत्रा पौर्णमासीव शारदी प्रचचार च वेगेन त्रस्ता चैव वसुन्धरा पीड्यमाना बलौघेन तेन सागरवर्चसा ततः शुश्रुवुराकृष्टम् लङ्कायाम् काननौकसः भेरी मृदङ्गसङ्घुष्टम् तुमुलम् लोमहर्षणम् बभूवुस्तेन घोषेण संहृष्टा हरियूथपाः अमृष्यमाणास्तद्घोषम् विनेदुर्घोषवत्तरम् राक्षसास्तत्प्लवङ्गानाम् शुश्रुवुस्तेऽपि गर्जितम् नर्दतामिव दृप्तानाम् मेघानामम्बरे स्वनम् दृष्ट्वा दाशरथिर्लङ्काम् चित्रध्वजपताकिनीम् जगाम मनसा सीताम् दूयमानेन चेतसा अत्र सा मृगशावाक्षी रावणेनोपरुध्यते अभिभूताग्रहेणेव लोहिताङ्गेन रोहिणी दीर्घमुष्णम् च निःश्वस्य समुद्वीक्ष्य च लक्ष्मणम् उवाच वचनम् वीरस्तत्कालहितमात्मनः आलिखन्तीमिवाकाशमुत्थिताम् पश्य लक्ष्मण मनसेव कृताम् लङ्काम् नगाग्रे विश्वकर्मणा विमानैर्बहुभिर्लङ्का सङ्कीर्णा रचिता पुरा विष्णोः पदमिवाकाशम् छादितम् पाण्डुभिर्घनैः पुष्पितैः शोभिता लङ्का वनैश्चित्ररथोपमैः नानापतगसङ्घुष्टफलपुष्पोपगैः शुभैः पश्यमत्तविहङ्गानि प्रलीनभ्रमराणि च कोकिलाकुलखण्डानि दोधवीतिशिवोनिलः इति दाशरथी रामो लक्ष्मणम् समभाषत बलम् च तत्र विभजच्छास्त्रदृष्टेन कर्मणा शशासकपि सेनान्ताम् बलादादाय वीर्यवान् अङ्गदः सह नीलेन तिष्ठेदुरसि दुर्जयः तिष्ठेद्वानरवाहिन्या वानरौघसमावृतः आश्रितो दक्षिणम् पार्श्वमृषभो नाम वानरः गन्धहस्तीव दुर्धर्षस्तरस्वी गन्धमादनः तिष्ठेद्वानरवाहिन्याः सव्यम् पार्श्वमधिष्ठितः मूर्ध्नि स्थास्याम्यहम् यन्तो लक्ष्मणेन समन्वितः जाम्बवांश्च सुषेणश्च वेगदर्शी च वानरः रक्षमुख्या महात्मानः कुक्षिम् रक्षन्तु ते त्रयः जघनम् कपिसेनायाः कपिराजोऽभिरक्षतु पश्चार्धमिव लोकस्य प्रचेतास्तेजसावृतः सुविभक्तमहाव्यूहा महावानररक्षिता अनीकिनी सा विबभौ यथा द्यौः साभ्रसम्प्लवा प्रगृह्य गिरिशृङ्गाणि महतश्च महीरुहान् आसे दुर्वानरालङ्काम् विमर्दयिषवोरणे शिखरैर्विकिरामैनाम् लङ्काम् मुष्टिभिरेव वा इति स्म दधिरे सर्वे मनांसि हरिपुङ्गवाः ततो रामो महातेजाः सुग्रीवमिदमब्रवीत् सुविभक्तानि सैन्यानि शुक एष विमुच्यताम् रामस्य तु वचः श्रुत्वा वानरेन्द्रो महाबलः मोचयामास तम् दूतम् शुकम् रामस्य शासनात् मोचितो रामवाक्येन वानरैश्च निपीडितः शुकः परमसन्त्रस्तो रक्षोऽधिपमुपागमत् रावणः प्रहसन्नेव शुकम् वाक्यमुवाचः किमिमौ ते सितौ पक्षौ लूनपक्षश्च दृश्यसे कच्चिन्नानेकचित्तानाम् तेषाम् त्वम् वशमागतः ततः स भयसंविघ्नस्तेन राज्ञाभिचोदितः वचनम् प्रत्युवाचेदम् राक्षसाधिपमुत्तमम् सागरस्योत्तरे तीरे ब्रुवन्ते वचनम् तथा यथा सन्देशमक्लिष्टम् सान्त्वयञ्श्लक्ष्णया गिरा क्रुद्धैस्तैरहमुत्प्लुत्य दृष्टमात्रः प्लवङ्गमैः गृहीतोऽस्म्यपि चारब्धो हन्तुम् लोप्तुम् च मुष्टिभिः न ते सम्भाषितुम् शक्याः सम्प्रश्नोऽत्र न विद्यते प्रकृत्या कोपनास्तीक्ष्णा वानरा राक्षसाधिपा स च हन्ता विराधस्य कबन्धस्य खरस्य च सुग्रीवसहितो रामः सीतायाः पदमागतः
सकृत्वा सागरे सेतुम् तीर्त्वा च लवणोदधिम् एष रक्षांसि निर्धूय धन्वी तिष्ठति राघवः ऋक्षवानरसङ्घानामनीकानि सहस्रशः गिरिमेघनिकाशानाम् छादयन्ति वसुन्धराम् राक्षसानाम् बलोघस्य वानरेन्द्रबलस्य च नैतयोर्विद्यते सन्धिर्देवदानवयोरिव पुरा प्राकारमायान्ति क्षिप्रमेकतरम् कुरु सीताम् चास्मै प्रयच्छाशु युद्धम् वापि प्रदीयताम् शुकस्य वचनम् श्रुत्वा रावणो वाक्यमब्रवीत् रोषसंरक्तनयनो निर्दहन्निव चक्षुषा यदि माम् प्रतियुद्धेरन् देवगन्धर्वदानवाः नैव सीताम् प्रदास्यामि सर्वलोकभयादपि कदा समभिधावन्ति मामकाराघवम् शराः वसन्ते पुष्पितम् मत्ता भ्रमरा इव पादपम् कदा शोणितदिग्धाङ्गम् दीप्तैः कार्मुकविच्युतैः शरैरादीपयिष्यामि उल्काभिरिव कुञ्जरम् तच्चास्य बलमादास्ये बलेन महतावृतः ज्योतिषामिव सर्वेषाम् प्रभामुद्यम् दिवाकरः सागरस्येव मे वेगो मारुतस्येव मे बलम् न च दाशरथिर्वेद तेन माम् योद्धुमिच्छति न मे तूणीशयान् बाणान् सविशानिव पन्नगान् रामः पश्यति सङ्ग्रामे तेन माम् योद्धुमिच्छति न जानाति पुरा वीर्यम् मम युद्धे स राघवः मम चापमयीम् वीणाम् शरकोणैः प्रवादिताम् ज्याशब्दतुमुलाम् घोरामार्तगीतमहास्वनाम् नाराचतलसन्नादाम् नदीमहितवाहिनीम् अवगाह्य महारङ्गम् वादयिष्याम्यहम् रणे न वासवेनापि सहस्रचक्षुषा युद्धेऽस्मि शक्यो वरुणेन वा स्वयम् यमेन वा दर्शयितुम् शराग्निना महाहवे वैश्रवणेन वा पुनः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 24 सर्गः।